अस्तु। सर्वादौ वयं भारतीयपरम्पराम् अनुसृत्य देवं स्मरामः। अतः देवस्तुतिं देवस्तुतिं कर्तुं मङ्गलाचरणं कर्तुम् अहम् आह्वयामि लक्ष्मीभगिनीम्। एकं निवेदनम् इतोपि अस्ति। नमो नमः। ये केऽपि प्रस्तुतयः येषां प्रस्तुतिः अस्ति ते कृपया वीडियो ऑन कृत्वा एव उपविशन्तु। अस्तु लक्ष्मी भगिनी। रविरुद्रपितामहविष्णुनुतं हरिचन्दन कुङ्कुम पङ्कयुतं मुनिवृन्द गजेन्द्र समानयुतं तव नौमि सरस्वती पादयुगम् शशिशोत्तसुधाहिमधामयुतं शरदम्बरबिम्ब समानकरं बहुरत्नमनोहर कान्तियुतं तव नौमि सरस्वती पादयुगम् कनकाब्जविभूषित भीतियुतं भवभाव विभावित भिन्न पदं प्रभुचित्त समाहित साधु पदं नव तव नौमि सरस्वती पादयुगम् मतिहीन जनाश्रय पारमिदं सकलागम भाषित भिन्न पदं परिपूरित विश्व मनेक भवं तव नौमि सरस्वती पादयुगम् सुरमौलिमणिदुति शुभ्रकरं विषयादिमहाभय वर्णहरं निजकान्ति विलायित चन्द्रशिवं तव नौमि सरस्वती पादयुगम् भवसागरमज्जन भीतिनुतं प्रतिपादित सन्तति कारणिदं विमलादिक शुद्ध विशुद्ध पदं तव नौमि सरस्वती पादयुगम् गुणनैककुला स्थिति भीति पदं गुणगौरव गर्वित सत्यपदं कमलोदर कोमल पादतलं कमलोदर कोमल पादतलं न तव नौमि सरस्वती पादयुगम् रविरुद्रपितामह विष्णुनुतं हरिचन्दन कुङ्कुम पङ्कयुतं मुनिवृन्द गजेन्द्र समानयुतं तव नौमि सरस्वती पादयुगम्। धन्यवादः। धन्यवादः लक्ष्मी भगिनी। अधुना यया संस्थया इदं सत्रम् आयोजितं तस्याः संस्थायाः गीतिकानिमित्तं सम्प्रति आह्वयामि प्रिया सुमनलता सक्सेना भगिनी। सुमनलता भगिनी। श्रुतिसार भार विचार हारं ग्राहयत प्रतिपल्मलं निज संस्कृतिं मनमोहिनीं संवर्धयत कविकुलकलम्
ऋषि मुनि महापुरुषादिभूषित संस्कृतं जनयत् श्रुतं संस्थान में तज जयतु भुवि उत्तर प्रदेश जगद्भुतम् वसुधादि कवि कमनीय रचना तारकं गुण मंदिरम् भवभूति पंचम वेद भारत भाव भावन चंदिरम् कवि कालिदास कला कलापम दर्शयत् कवि संश्रितम् संस्थान में तज जयतु भुवि उत्तर प्रदेश चमद्भुतम् प्राकृत कवित्व विकासकं मृदुपालिका व्यभिभावकम् पुरुषार्थ पद संसर्जकं प्रादेशिकं गुरुदर्शकं भाषा प्रसारण धर्मलीनं लौकिकं बहुभावितं संस्थान में तज जयतु भुवि उत्तर प्रदेश चमद्भुतम् योग प्रयोग पुरोहितादि सुराष्ट्र वैभव रक्षकम् नेत्राणि मीलत चक्षुषा धृतमेव नेत्र विमोचकम् साहित्य दर्शन मूल भेति नवीन कवि गुण शोधकम् संस्थान में तज जयतु भुवि उत्तर प्रदेश चमद्भुतम् संस्थान में तज जयतु भुवि उत्तर प्रदेश चमद्भुतम्। धन्यवादः। धन्यवादः भगिनी। अस्माकं ये अतिथयः सन्ति तथा च ये केऽपि अद्य अस्माकम् अस्मिन् सत्रे उपस्थिताः सन्ति तेषां सर्वेषां गीतमाध्यमेन स्वागतं कर्तुं निवेदयामि प्रिया भगिनी। प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनम् प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनम् शब्दपुष्पैराचरामः शब्दपुष्पैराचरामः श्रीमतामभिनन्दनम् प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनम् अतिथिदेवा वयं हृदयं सभाजनपात्रं विधाय अतिथिदेवा वयं हृदयं सभाजनपात्रं विधाय प्रीतिकुङ्कुमाक्षतैर्भावैः समं तस्मिन् निधाय प्रीतिकुङ्कुमाक्षतैर्भावैः समं तस्मिन् निधाय नयनदीपैर्वयमकुर्मु नयनदीपैर्वयमकुर्मु मतिमतां नीराजनम् प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनम् प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनम् स्वागतं शुभवन्दनम् स्वागतं शुभवन्दनम्। धन्यवादः भगिनी। अद्य अस्मान् प्रेरयितुं सन्मार्गं दर्शयितुं च ये आदरणीयाः अतिथिमहाभागाः उपस्थिताः सन्ति तेषां परिचयं कारयितुं वाक्पुष्पैः स्वागतं कर्तुं च
अस्माकं समन्वयक महोदयः, परामर्शक महोदयाः, धीरज महोदयः अत्र उपस्थिताः सन्ति। अहं महोदयं निवेदयामि। महोदयः। ॐ हेमाद्रिपार्श्वे च तटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रैः सुरासुरेर्यक्षमहोरनाद्यै केदारमीशं शिवमेकमीडे केदारमीशं शिवमेकमीडे। मानव जीवनस्य पाशविक प्रवृत्तिभ्यः समुद्धारकं पशुपाक्ष विमोक्षणं भगवन्तं पशुपतिनाथं सादरं प्रणिपत्य उत्तरप्रदेश संस्कृत संस्थानेन समायोजितेऽस्मिन् योगस्य भाषा संस्कृतमिति विषयमवलम्ब्य प्रेरणासत्रेऽस्मिन् अस्माकं महता सौभाग्येन सम्प्राप्तानां श्रीमतां तत्र परिचयं कर्तुम् अहं तावद् वक्तुम् उपचक्रमे। अद्य अस्माकम् अस्मिन् सत्रे डॉक्टर नवराज निरोला महाभागाः ये श्री धनुष्कोटि संस्कृत वेदाश्रमस्य झापा इति स्थलस्य सह प्राध्यापकाः विद्यन्ते। एषः वेदाश्रमः नेपाल सर्वकारद्वारा मान्यता प्राप्तः। श्रीमताम् अध्ययनं सम्पूर्णानंद संस्कृत विश्वविद्यालय वाराणसीतः सुसम्पन्नम् अथ च विद्यावारिधि श्री काशी विश्व हिंदू विश्वविद्यालयतः महोदयेन अधिगता। श्रीमतां तावद् अभिनन्दनं व्याहरामि। स्वागतं ते महाविद्वन् नवराज महामते। संस्कृतस्य प्रसाराय कार्यं यत् त्वया कृतं झापानिलय भूतस्य धनुष्कोटि स्थितस्य च वाणी सेवाय यः पूर्णं जीवनं समर्पितं। काशी क्षेत्रे समायाता संपूर्णानंद संविदा वाराणसी महामंदिरे विद्यावारिधि पूरिता भवता प्रतिभायुक्तं वदनं दीप्तिमत् कवि नम्रं कुर्मः सत्कारं स्वागतं सादरं वयम्। भवतां संस्थानपर्तया अस्माकं प्रशिक्षकाणां पर्तया अस्मिन् सत्रे हृद्यं स्वागतम् अभिनन्दनं च वयं सर्वेपि व्याहरामः। एतत् ऑनलाइन सत्रम् अत्र न केवलम् उत्तरप्रदेशस्य अपि तु भारतस्य समेषामपि राज्यानां शिक्षार्थिनः विद्यन्ते। अतः एतत् सत्रम् अन्ताराज्यीयं नाम राष्ट्रियं तु आसीत्, भवताम् अत्र आगमनेन एतत् सत्रम् अन्ताराष्ट्रियं सत्रं संजातं। भारत नेपालयोः सांस्कृतिकः सम्बन्धं वयं यदा पश्यामश्चेत् पुराकालादेव घनिष्ठः सांस्कृतिकः सम्बन्धः भारतदेशः नेपालदेशात् वहतः स्तः। एषः सम्बन्धः न केवलं राजनैतिकः न वा आर्थिकः अपि तु धार्मिकः भाषिकः सांस्कृतिकः च प्रगाढः वर्तते। एतयोः देशयोर्मध्ये सम्पर्कः आदिकालतः एव जातः, यद् अद्यापि सजीवं स्वीयं सेवितां निर्वहति। भारते अथ च नेपालदेशे हिन्दूधर्मस्य तत्र प्रगाढः प्रभावः दृश्यते। नेपालः एकं हिन्दू राष्ट्रम् इत्यपि पूर्वम् अभवत्। तत्र अस्माकं रामायण महाभारतादयः उभयोरपि देशयोः लोकजीवने काव्ये नाटके महत्वं स्थानं च धरन्ति। तो भवता तत्र समेषामपि पर्तया अभिनन्दनं व्याहृत्य अस्मिन् सत्रे अस्माकं प्रेरणादातॄणां मान्य निदेशक महोदयानां वरिष्ठ प्रशासनिकानां अस्याः ऑनलाइन प्रशिक्षण एवं पाठ्यक्रम निर्माण योजनायाः योजना प्रभारिणां श्रीमतां श्री भगवान सिंह चौहान महोदयानां अथ च अस्माकं प्रशिक्षण प्रमुखानां सर्वे समेषामपि समन्वयकानां सत्रस्य समायोजकानां प्रशिक्षकाणां
सर्वेषामपि अभिनन्दनं व्याहृत्य अत्र मङ्गलाचरणम् आरभ्य शान्तिमन्त्रं यावत् येऽपि केऽपि शिक्षार्थिनः अत्र स्वकीयां सहभागितां निर्वक्ष्यन्ति तेषां सर्वेषामपि एकतन्त्रेण सादरं स्वागतं व्याहृत्य अहं तावत् आत्मानं धन्यं मन्ये। अन्ये ये केऽपि प्रत्यक्षतया परोक्षरूपेण वा अत्र अस्माकम् अस्य सत्रस्य समायोजने सहकारं कृतवन्तः तेषां सर्वेषामपि संस्कृतानुरागिणां सामाजिकजनानां तन्त्रेण हृद्यं स्वागतम् अभिनन्दनं च। अन्ताराष्ट्रीय योग दिवसः एवं च संस्कृतम् इत्येतद् यदा वयं पश्यामश्चेत् संस्कृत योग संयोजनस्य अभिनवप्रस्तावनायाः भूमिकां याम् अन्ताराष्ट्रीय योग दिवसः तत्र 21 दिनाङ्के समागच्छति। अस्मिन् इत्येतम् अवसरम् उपलक्ष्य देशे विदेशे विविधेषु स्थानेषु योगसम्बद्धाः कार्यक्रमाः आयोज्यन्ते। प्रचारमाध्यमेषु योगविषयकं विविधानि लेखनानि वार्ताः चर्चाः प्रमुखतया दृश्यन्ते। किन्तु अस्मिन् समागमे एकः अत्यन्तं गम्भीरः प्रश्नः अपि अस्माभिर्चिन्तनीयः यत् अद्यावधि यस्तावत् उपेक्षितः आसीत् स च अस्ति योगस्य संस्कृतभाषया सह सम्बद्धता। योगशास्त्रं मूलतः संस्कृतभाषायामेव उद्भूतम्। तथापि अद्य यदा वयं योगः विश्वस्तरे प्रचारं योगस्य कुर्मः तदा तस्य आधारभूता या भाषा या संस्कृति तस्मात् शनैः शनैः तत्र वियुज्यते। अतः अस्माभिः संस्कृतानुरागिभिः संस्कृतं येन अधीतं तैः संस्कृतशिक्षकवर्गेण च एषः उत्तमः अवसरः तेभ्यस्तावद् वर्तते यः योगदिवसस्य निमित्तेन उपयोगी क्रियते चेत् न केवलं संस्कृतभाषायाः संरक्षणम् अपि तु तस्य पुनर्जागरणमपि सुलभतया साध्यमस्ति। तत्र पञ्चसूत्रात्मका एका तत्र व्यवस्थितः प्रस्तावः अस्माभिः तत्र पञ्चसूत्री इति योजना तावत् विचिन्त्य इति योजनां वयं विचिन्त्य योगस्य भाषा संस्कृतम् इत्येतं विषयम् अत्र उर्रीकृत्य एतानि अस्य मासीय सत्राणि समायोजितवन्तः। तत्र योगस्य भाषा संस्कृतम् इति अवधारणां सुदृढीकृत्य वयं प्रचारं कुर्मः। योगशास्त्रस्य अधिकतमाः मूलग्रन्थाः पातञ्जलसूत्रं, भगवद्गीता, हठप्रदीपिका, योगवासिष्ठम् इत्यादयः समीपग्रन्थाः संस्कृतभाषायामेव उल्लिखिताः सन्ति। योगविज्ञानस्य शब्दावली अपि प्रारम्भिकतया संस्कृतेनैव विकसिता। अतः योगः न केवलं शरीरेण अपि तु भाषया अपि संस्कृतेन सम्बद्धः वर्तते। इति तत्र पुनः योगस्य अपरं योगस्य गूढबोधनार्थं संस्कृतभाषा ज्ञानम् अनिवार्यं। योगः कर्मसु कौशलं, योगस्य वृत्तिनिषेधः, प्रणवाध्यानात् अपर्णो वर्णः। एवमेव यदा श्लोकाः सूत्राणि वा पठ्यन्ते तदा तेषां यथार्थम् अवगन्तुं संस्कृतज्ञानम् आवश्यकम्। अनुवादेन तु केवलम् अपूर्णता भवति, अपि तु कालक्रमेण मूलार्थस्य विकृतिरपि जायते। अतः अस्माभिः तत्र संस्कृतस्य ज्ञानम् अत्र वैशिष्ट्येन द्रष्टव्यम्। तृतीयं तावत् मूलग्रन्थपठनम्, अनुदितग्रन्थस्य स्थापने प्रतिष्ठापनीयम्। अद्यतने काले अनुदितग्रन्थानां तत्र अनुदितग्रन्थेषु अनुवादस्य दृष्टिकोणः भाषान्तरस्य सीमिततया मूलभावनाया अपूर्ण प्रतिबिम्बं तत्र लक्ष्यते। अतः छात्रैः योगप्रेमिभिः वा मूलसंस्कृतग्रन्थाः एव पठनीयाः, न तु अनुदितग्रन्थाः। चतुर्थं तावत् योगं केवलम् आसनप्राणायामयोः निष्ठा न स्यात्, समग्र योगवाङ्मयस्य बोधः तत्र बोधनीयः। वर्तमाने योगस्य नाम्ना केवलं शारीरिकक्रिया एव विख्याताः सन्ति। यथा
आसनं प्राणायामः ध्यानञ्च। परन्तु योग वाङ्मये दर्शनम् आचार शुद्धि मूलरूपेण यदा वयं पञ्चभूत शुद्धिम् अपि कुर्मः पूजा समये पूजनात् प्राक् तदपि अस्या एव अन्तर्भूतम्। तो शब्दान् आत्मानुशासनस्य मोक्षदर्शनम् इत्यादयः आत्मानुशासनं मोक्षदर्शनम् इत्यादयः अपि प्रमुखानि अङ्गानि अत्र सन्ति। भगवद्गीता योगदर्शनस्य सर्वतोमुखी तत्र प्रस्तुति एव। अत्रैव संस्कृतग्रन्थज्ञानं सविशेषं तत्र उपयोक्तव्यं। चतुर्थम् अन्तं तावत् एतद् वक्तुमिच्छामि। संस्कृतयोगयोः पुनः संयोगाय सङ्घटितः प्रयासः आवश्यकः। वर्तमान योग प्रशिक्षणं यदि संस्कृतबोधयुक्तं न स्यात् तर्हि योगस्य आध्यात्मिकता तत्त्वबोधः दर्शनीयता च लुप्यते। तेन संस्कृतमहाविद्यालये विश्वविद्यालये योगशिक्षायां सहभागः करणीयः। योगकेन्द्रेषु संस्कृतपठनं च अनिवार्यं कर्तुं योजना निर्मातव्या। यदि एतद् संयोजनं क्रियते तर्हि संस्कृतस्य प्रचारस्य नवद्वारम् उद्घटितं भविष्यति। योगशास्त्रस्य भाषा संस्कृतभाषा, योगस्य यथार्थज्ञानाय संस्कृतबोधः आवश्यकः। मूलसंस्कृतग्रन्थपठनमेव विश्वसनीयं साधनं। योगवाङ्मयं केवलम् आसनप्राणायामयोः न स्यात्। योग-संस्कृत-संयोजनं संस्कृतस्य पुनरुज्जागरणस्य नवमार्गः इत्येते तत्र पञ्च अंशान् इत्येतानेव पञ्च अंशान् आधृत्य अत्र अस्माकं ऑनलाइन प्रशिक्षण पाठ्यक्रम योजनायाः अङ्गत्वेन अस्मिन् योगमासे जून मासे अन्ताराष्ट्रीय योग दिवसम् अवलम्ब्य योगस्य भाषा संस्कृतमिति विषयं वयं सर्वेपि निश्चय्य एतानि सत्राणि तत्र समाचरितवन्तः। सत्रेऽस्मिन् अद्य महता सौभाग्येन श्रीमताम् अत्र सहभागिता अस्माभिः प्राप्ता। श्रीमतां पुनरेकवारं सादरम् अभिनन्दनं व्याहृत्य समेषामपि अत्र उपस्थितानाम् अभिनन्दनं विधाय अहम् अत्र स्वकीयां वाणीं विरवयामि। जयतु संस्कृतं, जयतु भारतं, योगस्य भाषा संस्कृतं। धन्यवादाः। अग्रे सञ्चालक महोदय। धन्यवादाः महोदयः। अधुना यतोहि अयं मासः योगमासः इति समाचर्यते, अतः अस्माकं केचन छात्राः योगासनं कर्तुम् इच्छन्ति, योगासनं दर्शयितुम् इच्छन्ति। अतः योगासनाय सर्वादौ अहं निवेदयामि संस्कृतिं। संस्कृति अस्तु। अग्रे अहं योगासनाय एव निवेदयामि विदुषी अग्रवाल भगिनी। आं महोदय, एक निमिषम्। नमो नमः सर्वेभ्यः। सुप्रभातं। मम नाम विदुषी। अद्य अहम् अर्धमत्स्येन्द्रासनं कर्तुं विधिः दर्शयामि। सज्जां कुर्वन्तु। भूमेः उपरि कटः प्रसार्य पादौ प्रसार्यौ च उपविशन्तु। पादं मोचयन्तु। दक्षिणपादं मोचयित्वा वामपादं बहिः स्थापयन्तु। शरीरं परिभ्रमन्तु। वामहस्तेन दक्षिणजानुनीं निपीड्य दक्षिणहस्तेन वामपादगुल्फं धारयितुं प्रयत्नः कुर्वन्तु। शरीरं परिभ्रमन्तु। कण्ठं वामभागे कृत्वा शरीरं यावत् आरामं परिभ्रमन्तु। अस्मिन् मुद्रायां तिष्ठन्तु। अस्मिन् मुद्रायां किञ्चित् कालं तिष्ठन्तु। तदनन्तरं शनैः शनैः पुनः आगच्छन्तु। एतेन प्रकारेण विपरीतपक्षे अपि कथं करणीयम् अहं दर्शयामि। अस्य आसनस्य लाभानि: मेरुदण्डस्य मोचने, कब्जस्य मलावरोधयोः चिकित्सां कर्तुं
च सहायकं कुरुतः। पृष्ठवेदना न्यूनीकर्तुं सहायं करोति। पाचन संशोधयति। धन्यवादः सर्वेभ्यः। नमो नमः। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः भगिनी। अधुना योगस्य महत्त्वं वक्तुकामाः सन्ति केचन छात्राः। तेषु सर्वादौ निवेदयामि हिमानी भगिनी। हिमानी भगिनी। अस्तु, अग्रे वर्तते वर्षा भगिनी। योगस्य महत्त्वं वर्षा भगिनी। आर्या भगिनी। अस्ति भवत्याः म्यूट् अस्ति। नमो नमः सर्वेभ्यः। अद्य योगासनदिवसस्य कृते अहं कानिचित् वाक्यानि वदामि। प्रतिवर्षे जून मासस्य 21तमे दिनाङ्के अन्तर्राष्ट्रीयदिवसः भवति। भारतस्य प्रयासेन संयुक्तराष्ट्रसङ्घः इदं दिवसः अघोषयत्। योगासनैः शरीरे चित्ते च स्फूर्तिः जायते। योगासनैः जनाः कार्यप्रवीणाः भवन्ति। जनाः रोगरहिताः अपि भवन्ति। अधुना बहुषु देशेषु योगदिवसः आयोज्यते। अस्मिन् दिने सर्वे जनाः सम्मिल्य योगाभ्यासं कुर्वन्ति। भारतदेशे अपि भव्यम् आयोजनं क्रियते। देशविदेशेभ्यः नेतारः जनाः च आगच्छन्ति, योगासनानि कुर्वन्ति च। अयं दिवसः विद्यालयेषु महाविद्यालयेषु अपि आचर्यते। धन्यवादः। जयतु संस्कृतं, जयतु भारत। नमस्ते। धन्यवादः भगिनी। अग्रे वर्तते योगविषयम् अधिकृत्य निर्वाणशतकं रचितम् आदिशङ्कराचार्येण महोदयेन। तद् गातुम् अहम् आह्वयामि इन्दु भगिनी। निर्वाणशतकम्। सर्वेभ्यो नमो नमः। मम नाम इन्दु। योगस्य परमं लक्ष्यं मोक्षप्राप्तिः। अस्य मोक्षलक्ष्यप्राप्त्यर्थम् अद्वैत वेदांत दर्शनस्य प्रवर्तकः आदिगुरु शङ्कराचार्य 8 वर्षीय आसीत्। तदा सः स्वस्य गुरुम् अन्वेष्टुं नर्मदानद्याः तीरे भ्रमन् आसीत्। तदा सः ऋषि गोविन्दपादेन सह मिलितवान्। 8 वर्षीय शङ्करस्य अद्भुतं तेजः दृष्ट्वा गोविन्दपादः अभिभूतः। भवतः परिचयः कः, को असि इति पृष्टवान्। अस्मिन् विषये शङ्कराचार्येण यत् उत्तरं दत्तं तत् निर्वाणषट्कम् इति नाम्ना प्रसिद्धम् अस्ति। आत्मा किं न इति व्याख्याय आदिशङ्कराचार्य व्याख्यायते यत् आत्मा वस्तुतः किम् अस्ति। मनोबुद्ध्यहङ्कार चित्तानि नाहं न च श्रोत्रजिह्वे न च घ्राणनेत्रे न च व्योम भूमि न तेजो न वायु चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहं। न च प्राणसंज्ञो न वै पञ्चवायुः न वा सप्तधातुर्न वा पञ्चकोशः न वा पाणिपादौ न चोपस्थपायुः चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहं। न मे द्वेष रागो न मे लोभ मोहो
मदो नैव मे नैव मात्सर्यभावः न धर्मो न चार्थो न कामो न मोक्षः चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहं न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थं न वेदा न यज्ञः अहं भोजनं नैव भोज्यं न भोक्ता चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहं न मृत्युर्न शङ्का न मे जातिभेदः पिता नैव मे नैव माता न जन्म न बन्धुर्न मित्रं गुरुर्नैव शिष्यः चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहम् अहं निर्विकल्पो निराकाररूपो विभुत्वा च सर्वत्र सर्वेन्द्रियाणां न चासङ्गतं नैव मुक्तेर्न मेयः चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहम् धन्यवादः। धन्यवादाः भगिनी। अधुना अस्माकं केचन छात्राः सन्ति, ते कक्षायाः संस्कृतपठनस्य च अनुभवं वक्तुम् इच्छन्ति। अतः अहं निवेदयामि शशाङ्क शुभं महोदय। गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरुवे नमः। अद्य अहं स्वस्य संस्कृत ध्यानस्य प्रेरणां विषये किञ्चित् वक्तुम् इच्छामि। प्राचीनतमं समृद्धं च साहित्य संस्कृतम् अस्ति। मया यदा संस्कृत भाषायाः माधुर्यं व्याकरणस्य सौन्दर्यं च अनुभूतं तदानीमेव मम अन्तःकरणे संस्कृताध्ययनस्य गंभीरा प्रेरणा जाता। ऐसा भाषा केवलं भाषा नास्ति, अपितु संस्कृते मूलम् आत्मनि बन्धनं च अस्ति इति मया अनुभूतम्। मम भार्या अपि मया सह संस्कृतं पठति। आवाम् उभवपि गतेकं कालं यावत् सह पठन् कुर्मः स्मः। अस्माकं नियमितम् अभ्यासं दृष्ट्वा मम माता अपि अत्यन्तं प्रेरितः जातः। सा अपि संस्कृताध्ययनम् आरब्धवती। एषः एक महानः क्षणः आसीत् यदा मम परिवारस्य त्रयः सदस्याः संस्कृतं पठन्ति स्म। अहं मम भार्या माता च। वयं केवलं भाषा न पठामः, अपितु संस्कृतस्य माध्यमेन भारतीय संस्कृतेः गूढतां सांस्कृतिकं वैभवं च अनुभवामः। अस्य अभ्यासस्य फलरूपेण अस्माकं मध्ये आत्मीयता एकता च वर्धिता। संस्कृत भाषायाः अध्ययनं न केवलं शैक्षिकं लाभं दत्ते, अपितु जीवनस्य मूल्यवान शिक्षा अपि गच्छति। अतः मम समस्तेभ्यः अनुरोधः, संस्कृत भाषायाः अध्ययनं केवलं शब्दानां ज्ञानं न दत्ते, अपितु संस्कृत्या आत्मा जीवनस्य मूल्याः च
प्रत्यक्षम् अनुभवितुं साधनं भवति। जयतु संस्कृतं, जयतु भारतं। धन्यवादः सर्वेभ्यो नमो नमः। अहं योगस्य लाभं वक्तुम् अहं निवेदयामि सारिका भगिनी। सबको मेरा धन्यवाद। पहले योगासनस्य लाभः। यदि योगासनं कुर्मः तर्हि स्वास्थ्यं सम्यक् भवति। योगासनेन शरीरस्य अन्तःशक्ति जागृत भवति। योगासनात् पूर्वं महामृत्युञ्जयमन्त्रस्य जपं करणीयम्। योगासने ध्यानं करणीयं, तेन मनः शान्तः भवति। योगासनेन अस्माकं शरीरस्य प्रत्येकभागं जीवन्तः कर्तुं शक्यते। योगासने नासिकाद्वारा एव श्वासः स्व उच्चश्वासं महत्त्वं दीयते। यदि योगासनात् पूर्वम् ओम् इत्यस्य वारत्रयम् उच्चारणं कुर्मः चेत् सम्पूर्ण मस्तिष्के सुख शान्ति आगच्छति। योगासने सुखासन वज्रासन च अधिक लाभप्रदः भवति। योगासने सूर्यनमस्कारः अपि भवति। तस्मिन् वारः 12 भागः भवन्ति। अन्तिम एकहोरापर्यन्तं योगासनात् परम् ईश्वरं वदामि। अस्माकं शरीरं सर्वदा आनन्दं स्वास्थ्यवर्धक च भवेत्। धन्यवादः। धन्यवादाः सारिका भगिनी। अस्माकं अतिथिमहोदयाः आगताः सन्ति अधुना। चिन्ता नास्ति महोदय, भवति कदाचित्। अधुना निवेदयामि महोदयः आगच्छन्तु, अस्मान् उद्बोधयन्तु। ॐ ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। नमः सभाभ्यः सभापतिभ्यश्च। उत्तर प्रदेश संस्कृत संस्थान द्वारा समायोजितेस्मिन् कार्यक्रमेस्मिन् समुपस्थिताः आचार्याः शिक्षकादयः सर्वेपि समादरणीयाः मान्याः छात्रछात्राश्च समुपस्थितान् सर्वान् सादरं प्रणम्य विना कालक्षेपं कृत्वा विषयप्रवेशं चिकीर्षामि। अस्माकं निकटे एव योगदिवसः समागच्छन् अस्ति। तदेव मम विषय वर्तते। तत्र यद्यपि भवन्तः सर्वेपि योगविषये विज्ञाः सन्ति, तथापि अवसरः वर्तते योगदिवसस्य, अतः अस्मिन्नेव विषये चर्चा भवेत् इति श्रीमतां कामना वर्तते इति मन्ये। अस्तु, योगः कः इति प्रश्ने शास्त्रेषु नैकानि प्रमाणानि समुपलभ्यन्ते। तेषु महर्षिणा पतञ्जलिना योगसूत्रे यल्लक्षणम् उक्तं वर्तते तत् सर्वाधिकप्रियो वर्तते। तद्वर अस्ति योगः चित्तवृत्तिनिरोधः इति। योगश्चित्तवृत्तिनिरोधः इति न केवलं योगः शरीरस्य व्यायामस्य कृते एव, अपितु तस्य मुख्यं तात्पर्यं मुख्यं कार्यं तु योगश्चित्तस्य मनसः गमनं निरोधः एव इति तात्पर्यम्। योगो न केवलं शारीरिक व्यायाम एव। यदि केवल शारीरिक व्यायाम एव स्यात् योगः न उच्यते इति मन्ये। अस्तु, योगशब्दस्य अस्माकं शास्त्रे कुत्र कुत्र परिचर्चा वर्तते इति विषये अत्र वदामि। योगशब्दस्य कुत्रचित् ऋग्वेदे अपि
सर्वप्राचीनग्रन्थः ग्रन्थे ऋग्वेदे अपि योगशब्दस्य प्रयोगः दृश्यते, परन्तु तत्र अष्टाङ्गयोगविषय इति चर्चा रूपेण नैव। तत्र मनः संयमः, ध्यानम्, एकाग्रता एतान् कृते उल्लेखितः वर्तते। तत्र मन्त्रः, तत्रत्य मन्त्रः वर्तते, युज्यते मन उत युज्यते धियो विप्रासः कं धीराः इति। ऋषयः ध्यानद्वारा, ध्यानमाध्यमेन मन बुद्धिं च आत्मानं परिगच्छन्ति इति तात्पर्यम्। अन्यत्रपि वर्तते वर्णनम्। यथा शिवपुराणे भगवतः शिवम् आदियोगी इति उक्तं वर्तते। श्रीमद्भागवते कपिल महोदयः, भगवान् कपिलः स्वमातरं सांख्ययोगस्य, सांख्यदर्शनस्य चर्चां कुर्वन्ति, ज्ञानं ददाति। तस्मिन् समये मातरं योगविषये अपि वदति, कथयति। श्रीमद्भगवद्गीतायां भगवान् श्रीकृष्णः अर्जुनं कथयति, अर्जुन इमं विवस्वते योगं प्रोक्तवान् अहम् अव्ययम्। अर्जुन, अहं पूर्वं विवस्वते सूर्याय इमं योगम् उक्तवान् आसम् इति। परन्तु अधुना भवन्तं मया कथ्यते इति। अस्य तात्पर्यं किम् अस्ति इति चेत् योगः प्राचीनकालादेव समागच्छन् वर्तते, न हि केवलम् अधुना एव योगः अस्ति इति तात्पर्यम्। अस्तु, सर्वत्रापि शास्त्रे योगस्य चर्चा वर्तते, यथा ऋग्वेदे वर्तते, उपनिषदि अपि वर्तते। श्वेताश्वेतरोपनिषदि लिखितं वर्तते, योगेनात्मनि पश्यन्ति केचिदात्मानमात्मना। केचन साधकाः योगमाध्यमेनैव आत्मनि आत्मज्ञानं प्राप्नुवन्ति इति तात्पर्यम्। न केवलम् अन्य माध्यमेन, योग माध्यमेन एव आत्मज्ञानं प्राप्नुवन्ति इति तात्पर्यम्। कठोपनिषदि वर्तते तत् चर्चा। तत्र किम् उल्लेखितं वर्तते, यन्मनः वर्तते तद् अतीव चञ्चलः। इन्द्रियमाध्यमेन मनः अतीव चञ्चलो भवति, तस्य निग्रहणं करणीयं। तद् निग्रहणमाध्यम योग इति तात्पर्यम्। योगी युञ्जित सततम् आत्मानं रहसि स्थितः इति कुत्रचित् वर्तते। योगी सततं निरन्तरं रहसि एकान्तस्थाने एकान्ते स्थित्वा आत्मानं युञ्जित चित्तम् एकाग्रं कृतवन्तः इति कृतः। अस्तु, एतत्तु योगिनः विषये चर्चा वर्तते, कीदृशः, कुत्र कुत्र वर्णनं वर्तते इति। योगस्य स्वरूपविषये किञ्चित् वयं पश्यामः। योगस्य विषये शास्त्रे किं अवधारणा वर्तते इति चेत्, वेदः कथयति, वेदे योगस्य तात्पर्यं ध्यानं, प्राणनियन्त्रणः, आत्मज्ञानम् इति वेदस्य तात्पर्यं। योगशब्दस्य तात्पर्यं वेदे ध्यानं, प्राणनियन्त्रणः, आत्मज्ञानम् इति। तत्रैव उपनिषद् किं कथयति वेदविषये, योगविषये इति, आत्मबोधकारक इति उपनिषदः कथयति। तत्तु ज्ञानमाध्यमेनैव आत्मा लभ्यते इति।
तत्र योगस्य धारणा का इति चेत् आत्मबोधककारक इति तात्पर्यम्। उपनिषदः तात्पर्यं योगस्य आत्मबोधककारके। श्रीमद्भगवद्गीता कथयति योगः न केवलम् एकम् एव वर्तते, योगस्य त्रयो भागाः इति। कर्मयोगः, ज्ञानयोगः, भक्तियोगश्च गीता कथयति। कर्मयोग विषये भगवता विस्तृतरूपेण श्रीमद्भगवद्गीतायाः 3 अध्याये विस्तृतरूपेण व्याख्या कृता। अर्जुनस्य समक्ष भगवान् कथयति, हे अर्जुन, कर्मस्य अपेक्षा ज्ञानं श्रेष्ठं वर्तते कथयति। पुनः अर्जुनः भगवन्तं प्रश्नं पृच्छति, भगवान् एतादृशं न कथयतु। पूर्वम् उक्तं कर्म श्रेष्ठ, पुनः कथयति ज्ञानं श्रेष्ठ। मन्मते मम बुद्धौ भ्रम जात, संशयो जात, किं कर्तव्यं? ज्ञानं श्रेष्ठम् इति मत्वा एतद् सर्वं त्यक्त्वा वनं गत्वा ध्यानं करणीयम् उत कर्म करणीयम् इति। पुनः भगवान् कर्म विषये कथयति, हे अर्जुन, समेषां कृते कर्म करणीयम्। यदि कर्म नैव क्रियते चेत् संसार खलु नैष्कर्मण्यः भवति। अतः सर्वे अहमपि कर्म एव करोमि। कीदृशरूपेण? कर्मयोगरूपेण करोमि इति तात्पर्यम्। अर्थात् कर्म क्रियते चेत् मनोयोगेन तत् कर्म करणीयः। यदि मनोयोगेन नैव क्रियते तत् कर्म न भवति, तत्तु केवल प्रकृतेः संयोजनम् एव भवति इत्यादि रूपेण भगवता तत्र व्याख्या कृता वर्तते। अनेनैव ज्ञानयोगस्य चर्चा अपि विस्तृतरूपेण कुर्वन्ति भगवता क्रियते। तदनन्तरं भक्तियोगस्य विषये क्रियते। अन्ते च भक्तियोगविषये सर्वं मयि एव अर्पणं कुरु इति तात्पर्यं वर्तते। तद् अन्यविषयः। अस्तु, अनन्तरं पुराणे किं वर्तते? योगशब्दस्य तात्पर्यं किं वर्तते इति चेत् तपः, समाधिः, ध्यानं, शिवयोगः इत्यादि पुराणेषु वर्णनं प्राप्यते। हठयोगे शरीरमार्गी साधना, शरीरं कष्टं दत्वा साधनं करणीयम्। तद्वारा आत्मज्ञानोऽपि भवति, भगवत् प्राप्तिरपि भवति इति हठयोगस्य तात्पर्यं वर्तते। परन्तु महर्षिणा पतञ्जलिना योगसूत्रे अष्टाङ्गयोगमाध्यमेन पुनः अन्यश्च एव व्याख्या कृता। अष्टाङ्गयोगमार्गेण व्याख्या कृता वर्तते। स अष्टाङ्गयोगः यम नियम आसन प्राणायाम प्रत्याहार धारणा ध्यान समाधयो अष्टाङ्गानि इति तात्पर्यम्। यमः इति सामाजिक आचरण नियमः। सामाजिक आचरण नियमः यमः अहिंसा, सत्यम, अस्तेयम, ब्रह्मचर्यम, अपरिग्रह इति पंचयमाः। अहिंसा माध्यमेन समेषां प्राणिनां दया भावना करणीयम् इति तात्पर्यम्। सत्यवदनं, सत्यमाध्यमेन एव समेषां कृते अस्माभिः समेषां कृते सर्वप्रियो भवितुं शक्नोति। सत्यमेव जयते इति अस्माकं शास्त्राणाम् उद्घोषं वर्तते। अतः योगस्य कृते सत्यस्याश्रयम् अनिवार्यम् इति वर्तते। अस्तेयं चौरकरणरहितं। चौरकरणं
मनसा अपि न भवेत्, वचसा अपि न भवेत्, कर्मणि तो न कदापि भवेत् इति। यदि कदापि कर्मणि यः चौरम हिंसां करोति कदाचित् शरीर द्वारा भवति, परन्तु तस्य मनसि तद् आशयं नासीत्। मार्गे गमनकाले कदाचित् पिपीलिकादयः पादौ आगच्छन्ति, तद् अस्माकं कृते तद् हिंसा न भवति, यतोहि अस्माभिः हिंसाकरणार्थं नैव अस्माकं गमनम् आसीत्। अतः तद् हिंसा अत्यधिक हिंसा नैव, परन्तु प्रकोष्ठे स्थित्वा अपि तस्य विषय कश्चिदपि केचिदपि प्राणिनः विषये तस्य मारणविषये चिन्तितं, तस्य मरणम् अवश्यं करणीयं, तस्य तं ताडनीयम् इत्यादिकं यदि मनसि चिन्तनं भवति चेत् प्रत्यक्ष शरीरद्वारा यद् मारणं भवति, हिंसा भवति, ततोपि अधिक दोष मनसा चिन्तनेन भवति। यदि मनसा तच्चिन्तनं न, मनसा यत् चिन्तनं वर्तते सर्वस्यापि कार्यस्य बीजं मन एव वर्तते। अतः बीजं मुख्यं न हि फलम्। अतः मनसा अपि तादृशं चिन्तनं नैव करणीयम्। अहिंसा, असत्यम्, अस्तेयम् इत्यादिकं मनसा नैव करणीयम् इति तात्पर्यम्। तदनन्तरं ब्रह्मचर्य। ब्रह्मचर्य न केवलम् अविवाहित जीवनम् एव नैव, समाजे दृश्यते श्रूयते यः अविवाहित तिष्ठति स ब्रह्मचारी इति, परन्तु तदेव नास्ति। ब्रह्मचर्यस्य तात्पर्यं मनसः संकल्प वर्तते। यद् अस्माकं चक्षुः अस्ति तद् अविषयोपरि गच्छति चेत् तदपि ब्रह्मचर्यस्य हानि वर्तते। यः अस्माकं कर्णौ यदि अश्रवणीयं वस्तु शृणोति चेदपि ब्रह्मचर्ये हानि वर्तते। अनेनैव प्रकारेण अन्यस्मिन् इन्द्रियेषु अपि ज्ञातव्यम्। ब्रह्मचर्य तेषु मुख्यं विवाहादिकं शारीरिक सम्पर्कं मुख्यम्। अनेनैव प्रकारेण अन्यत्रापि अन्येषु विषयेषु अन्येषु इन्द्रियेषु अपि अस्माभिर्ज्ञातव्यम्। अनेनैव प्रकारेण अपरिग्रह संग्रह न करणीय। यः योगं वास्तविकं योगं कर्तुम् इच्छति तेन परिग्रह न करणीय। परिग्रह इति संग्रहणम्। अनावश्यक वस्तूनि ये सन्ति तेषां संग्रहणं न करणीयम्। आवश्यकं तु सर्वेषां कृते वर्तते, योगिनां कृते अपि आवश्यकं वस्तूनां संग्रहणम् आवश्यकं भवति, परन्तु अनावश्यकस्य गृहस्थजीवने खलु अनावश्यक वस्तूनि अपि संग्रहणं करणीयं। कदाचित् कार्यम् आगच्छति इति विवाहकाले एव किञ्चित् द्रव्यं सञ्चयं करणीयम्। अनन्तरं कुत्रचित् गमनं भवति, बालाः भविष्यन्ति, रुग्णाः भविष्यन्ति इति मनसि ध्यात्वा पूर्वमेव किञ्चित् सञ्चयनं कर्तव्यम्। गृहस्थानाम् अस्माकं कृते, गृहस्थानां कृते। परन्तु ये योगिनः भवन्ति, योगमार्गे गन्तुम् इच्छन्ति, योगद्वारा आत्मसाक्षात्कारं कर्तुम् इच्छन्ति, परमात्मानं प्राप्तुम् इच्छन्ति वा, तेषां कृते एतत् सर्वे योगमार्गे बाधकाः भवन्ति। अतः एते सामाजिक आचरणं वर्तते।
समाजे यद् दृश्यते तद्द्वारा आत्मानम् एकाकी एव करणीयम्। एते पञ्च अहिंसा, सत्यम्, अस्तेयं, ब्रह्मचर्यम्, अपरिग्रहः एते सामाजिकानां कृते, सामाजिकाः अस्मिन् विषये पश्यन्ति, तेषां कृते वर्तते। अथ प्रथम समाजं दृष्ट्वा आचरणं करणीयम्। अनन्तरं स्वानुरूप स्वस्यानुशासनं नियमः यमः समाजस्य कृते, नियमः आत्मानं कृते, स्वस्य कृते। शौचं, संतोषः, तपः, स्वाध्याय, ईश्वर प्रणिधानानि एते आत्मानं कृते, न हि समाजस्य कृते। शौचं शरीरस्य शुद्धता, पवित्रता। शरीर शुद्धकरणाय किं किम् आवश्यकं वर्तते इति चेत् भोजनकाले भोजनपदार्थस्य शुद्धता। यदि कश्चित् तपस्विनं तं योगिनं क्रोधतया कश्चित् वस्तु ददाति चेत् तस्य योग समये मनसि विकृति आगति, विकार आगच्छति, योग नैव भवति। तपस्यायां विघ्न आगच्छति। अतः पल्लाण्डु इत्यादिकं भोजनं नैव करणीयम्। शौचं, भोजने शौचं शुद्धतया। अभक्त ये वस्तूनि सन्ति तद् नैव ग्रहणीयम्। ये अशुचिकाः सन्ति तैः प्रदातेभ्य वस्तु अपि नैव ग्रहणीयम्। यदि अस्माकं शरीरे शौचादिकं गमनं, चितास्थल गमन मैथुनकाले धृतं वस्त्रं धृत्वा यदि वयं योगासनम् अथवा ध्यानं क्रियते, तपस्या जप इत्यादिकं क्रियते, तदपि मनः समीचीनं न भवति। अतः वस्त्रशुद्धमपि आवश्यकम्। पात्रशुद्धं, भोजनशुद्धं, वस्त्रशुद्धम् इत्यादिकं शौचं ज्ञातव्यम्। अनेनैव प्रकारेण अन्यत्रापि द्रष्टुं शक्यते सूक्ष्मरूपेण, परन्तु स्थूलरूपेण शुद्धित्रयं द्रष्टव्यम्। तदनन्तरं सन्तोषः करणीयम्। यल्लब्धं वर्तते तत्काले, योगसमयकाले, तपस्याकाले अस्माकं पार्श्वे यल्लब्धं वर्तते तत् समीचीनं। भगवता एतावदेव इच्छा अस्ति इति मनसि धृत्वा सन्तोषः धारणीयः। यदि तत्र असन्तोषः भवति, एतत् नैव, एतत् भवनीयम्, अत्र उष्ण वर्तते, जपकरणाय शैत्यम् आवश्यकम् इत्यादिकं यदि मनसि आगच्छति चेत् तत्र तदपि बाधा वर्तते। अतः अनुशासनं किं वर्तते? यल्लभ्यते तत्रैव सन्तोषः करणीयः इति। तदनन्तरं तपः करणीयः। तपः संक्षेपेण अहं समाप्तं करोमि। तत् शौच, सन्तोष, तप, स्वाध्याय इति पुनः पुनः पठनं, तद्विषये चिन्तनं करणीयम्, ईश्वरप्रणिधानम् अथ ईश्वरभक्ति करणीयम् इति स्वकीयनियमाः सन्ति। एतद् स्वकीयनियमे आगच्छन्ति। तदनन्तरम् आसनं, यमः नियमः आसन इति। आसनं कीदृशं? स्थिरसुखम् आसनं। स्थिरं भवतु, सुखदं च भवतु, एतद् एव आसनस्य तात्पर्यम्। एतद् शारीरिक नियमः वर्तते। तद् अन्येपि ये आसनानि सन्ति, योगकरण समये ये आसनानि सन्ति, तत्र तात्पर्यम्। अनन्तरं प्राणायामः, श्वासप्रश्वासयोः नियन्त्रणं। प्राणायामः इति श्वासप्रश्वासयोः नियन्त्रणं। श्वासप्रश्वासयोः गतिविच्छेद इति तत्र सूत्रे वर्तते। तत्र वयं
स्वीकृत्य तत्रैव अन्ते एव धारणीय, बहिः त्यक्त्वा पुनः अन्त विच्छेद करणीय, तद् प्राणायाम वर्तते इति तात्पर्यम्। अनन्तरं प्रत्याहार। प्रत्याहार इति तात्पर्यं यः अस्माकं चित्तं वर्तते खलु, तद् यदि चित्तम् आत्म प्रति गच्छति चेत् सर्वाणि इन्द्रियाणि अपि तत्रैव गच्छन्ति। यदि चित्तम् आत्मनं प्रति गच्छति सर्वाणि इन्द्रियाणि अपि गच्छन्ति। एतद् प्रत्याहार नाम इन्द्रियाणां निग्रह इति ज्ञातव्यम्। प्रत्याहारस्य तात्पर्यम् इन्द्रियाणां निग्रह। इन्द्रियाणां साक्षात् निग्रहं नैव कर्तुं शक्यते। अस्माकं तेषु मनः एव क्लिष्टं वर्तते। अतः समेषाम् एकादश इन्द्रियाणां प्रमुख मनः वर्तते। अतः मनस्य एव निग्रहं तात्पर्यम्। अतः चित्तमेव आत्मनि परमात्मनं प्रति गमनाय प्रेरणं करणीयम्। तस्य कृते पुनः पुनः अभ्यास करणीय। एतद् प्रत्याहारस्य तात्पर्यम् इन्द्रियस्य निग्रह इति। अनन्तरं धारणा। धारणा इति देशबन्धः चित्तस्य धारणा इति तत्र योगसूत्रे वर्तते। अस्य देशबन्धः अत्र एकस्मिन् एव विषये, देशबन्धः एकस्मिन् एव विषये अस्माकं चित्तं धारणीयं, तत्रैव धारणीयं। तदेव धारणा इति। एकस्मिन् एव विषये निरन्तरं चिन्तनं करणीयं, तदेव धारणा। कस्मिन् विषये? आत्मनि विषये, परमात्मनि विषये वा निरन्तरं चिन्तनं, सा एव धारणा ज्ञातव्या। एकाग्रता, समग्रतया वक्तुं शक्यते एकाग्रता इति करणीया। धारणास्य तात्पर्य अत्र एकाग्रता इति। अनन्तरम् आगच्छति ध्यानम्। ध्यानम् इति किम्? तत्र प्रत्ययैकतानता इति सूत्रं वर्तते। ध्यानम् इति प्रति एकतानता। अस्य तात्पर्यं विचारे, अस्माकं विचारे चित्तस्य नैरन्तर्य प्रवाह यद् वर्तते, यथा उच्यते खलु भगीरथरथ खातावच्छिन्न जलप्रवाह भागीरथी इति उच्यते। अनेनैव भगीरथ खातावच्छिन्न जलप्रवाहवत् निरन्तरं प्रवाह चित्तस्य आत्मनि परमात्मनि वा या धारा वर्तते सा ध्यानम् इति तात्पर्य। अर्थात् निरन्तर धारणा ज्ञातव्या। अनन्तरं समाधि। तदेवार्थमात्र निर्भासं स्वरूप शून्यम् इव समाधि इति सूत्रं तत्र योगसूत्रस्य सूत्रं वर्तते। अर्थात् विषयमात्रे न हि अन्यत्र, तद् विषयमात्रे एक स्वरूपे न हि अन्यत्र ध्यानं न भवति, एकत्रैव भवति। पुनश्च स्वम् अपि विस्मरति वत्, नैव विस्मरति, विस्मरति वत्। सम्प्रति किं करणीयम् अहं तदेव जानाति। स आत्मनं परमात्मनं वा चिन्तनं करोति, तद् भिन्नं न किञ्चिदपि जानाति। एतादृशी अवस्था, एतादृशी या अनुभूति भवति, य योग करोति तस्य या तादृशी अनुभूति, सा अवस्था, तादृशी अवस्था एव समाधि इति योग विषये गुरुभिः उक्तम् आसीत्। तदेव मया अधुना उक्तम् इति उक्त्वा अत्र विरमामि। धन्यवादः। अस्तु, तर्हि कार्यक्रमस्य अन्तिमचरणे वयं स्मः। अतः
धन्यवाद ज्ञापनस्य समयः अस्ति अयं। धन्यवाद ज्ञापनाय अस्माकं प्रशिक्षकेषु महेन्द्रमिश्रमहोदयं निवेदयामि। धन्यवादः। गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवामभागं नारायणः प्रियमनं गमदापहारम् वाराणसीपुरपति भज विश्वनाथं वाराणसीपुरपति भज विश्वनाथं। नमस्कारः, नमो नमः सर्वेभ्यः। उत्तरप्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां प्रथम द्वितीय स्तरीय भाषा शिक्षण कक्षाणां पक्षतः योगस्य भाषा संस्कृतम् इत्यस्य विषये प्रेरणासत्रं समाचर्यते। तस्य अंतर्गते कार्यक्रमे अस्मिन् भवतीनां च हार्दं स्वागतम् अभिनन्दनम्। एतदस्माकं महत् सौभाग्यं यत् संस्कृतस्य परमविद्वांसः श्रीमन्तः नवराज महोदयः अस्माकं मध्ये समुपस्थिताः। महोदयस्य वचनानि श्रुत्वा वयं समेपि प्रसन्नाः। महोदयेन यत् किमपि प्रतिपादितम् अहं संक्षेपेण वक्तुम् इच्छामि। यथा महोदयेन उक्तं यत् योगः चित्तवृत्तिः निरोधकः भवति। योगः न केवलं शारीरिकम् अपि तु मानसिकमपि भवति। वेदेषु ऋग्वेदे योगस्य विषये लिखितमस्ति। न केवलं वेदेषु अथ च अस्माकं याः उपनिषदाः सन्ति तो तत्रापि योगस्य विषये बहु किमपि लिखितमस्ति। योगस्य विधयः, योगः कथं करणीयं, तेषां लाभः कः इति। पुनः योगेन किं भवति? संयमः भवति। अस्माकं कुत्र संयमः? बुद्धेः संयमः, मनसः। पुनः ध्यानं भवति, एकाग्रता आगच्छति। योगेन मनसः बुद्धेः नियन्त्रणं कर्तुं शक्नुमः वयं। प्राचीनकालादेव योगः अस्माकं संस्कृतिमध्ये समागतः। योगस्य स्वरूपविषये यदि शृणुमः जानीमः तर्हि ध्यानं, प्राणनियन्त्रणम्, आत्मज्ञानम् इति एतेषां स्वरूपः, योगस्य स्वरूपाः। उपनिषदेषु आत्मबोधक कारकरूपेण अपि योगस्य महत्त्वं लिखितमस्ति। गीतायां योगस्य त्रिविधाः विधयः लिखिताः सन्ति। प्रथममस्ति कर्म, द्वितीयं ज्ञानं, तृतीयं भक्तिः। पतञ्जलिना अष्टाङ्गयोगविषये प्रतिपादितं। योगस्य एकः स्तम्भः भवति ब्रह्मचर्य, तो तस्य पालनम् अतीव आवश्यकम्। महोदयेन पुनः उक्तं यत् समाजस्य अनुसारेण एव अस्माभिः आचरणं करणीयम्। स्वस्य कृते नियमानां पालनमपि अतीव आवश्यकम्। तो महोदयेन यत् उक्तं तद् वयं पाथेयरूपं स्वीकृत्य अग्रे चलामः इति अस्माकं हृदये भावना भवितव्या। सत्रस्य प्रेरणादायकेभ्यः, अस्मत् संरक्षकेभ्यः, मान्य निदेशकेभ्यः, श्रीमन्तः विनय श्रीवास्तव महोदयेभ्यः अपि अहं हार्दं धन्यवादं विज्ञापयामि। संस्थानेन सञ्चालितायाः समग्र सम्भाषण योजना प्रभारी रूपेण यः दायित्वं निर्वहति
तस्मै प्रधान सहायकाय श्री भगवान सिंह चौहान वर्याय अपि अहं धन्यवादं विज्ञापयामि। समग्रं प्रशिक्षणं येषां नेतृत्वे भवति, नेतृत्वे सम्पाद्यते, तादृशः अस्माकं प्रशिक्षण प्रमुखेभ्यः, अस्माकम् अभिभावकेभ्यः, सुधिष्ठिकुमार मिश्र महाभागेभ्यः अपि अहं धन्यवादं वितरणोमि। योजना समन्वयने, कक्षा प्रबन्धने, प्रशिक्षक प्रबन्धने च निरन्तरं निरतेभ्यः प्रातः कालात् आरभ्य रात्रिपर्यन्तम् अहर्निशं ये कार्यं कुर्वन्ति, अस्माकं मार्गदर्शनं कुर्वन्ति, तादृशाः अस्माकं समन्वयकाः आचार्य धीरज मैठाणी वर्यः, श्री दिव्यरंजन महोदयः, सुश्री राधा भगिनी इति एतेभ्यः अपि हार्दं धन्यवादं विज्ञापयामि अहम्। कार्यक्रमे मङ्गलाचरणं, संस्थानगीतिका, प्रतिभाप्रदर्शनम् इति एतेषु ये भागग्रहणं कृतवन्तः तेभ्यः शिक्षार्थिभ्यः, अन्येभ्यः उपस्थितेभ्यः, योजनायाः अस्याः प्राणभूतेभ्यः शिक्षार्थिभ्यः, अस्माकं सामाजिकेभ्यः च हार्दं धन्यवादं वितरणोमि। पुनः पुण्येन पुनरेकवारं सादरं सर्वेषां हार्दं धन्यवादं। जयतु संस्कृतं, जयतु भारतं, लसतु संस्कृतं चिरं, गृहे गृहे च पुनरपि। धन्यवादाः। कोटिशः धन्यवादाः महोदयेभ्यः। भवन्तः अत्यन्त सरलतया योगस्य अष्टाङ्गं स्पष्टीकृतवन्तः। केवलम् आसनानि एव योग इति या भ्रान्ति वर्तते तस्यापि निवारणं भवद्भिः सम्यक्तया कृतम्। न केवलम् आसनानि एव योग, अपितु यम नियम आसन प्राणायाम प्रत्याहार धारणा ध्यान समाधि एते अस्य मिलित्वा योग। पुनः बहु धन्यवादाः महोदयेभ्यः। अधुना अयं कार्यक्रमः समाप्तिं याति, अतः शान्तिमन्त्रेण सत्रस्य समाप्तिं कुर्मः। अतः शान्तिमन्त्राय अहं निवेदयामि डॉक्टर स्तुति भगिनी। धन्यवादः। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृतवाणी, सदने सदने जन जन वदने जयतु चिरं कल्याणी। सत्यशील सौंदर्य समीरा यानि जलागति सारा, छल छल कल कल प्रवहतु दिशि दिशि पावन संस्कृति धारा, पावन संस्कृति धारा। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। अमरवाड़ी।